అందరికీ నమస్కారం అండి. శివరాత్రి సందర్భంగా ఇక్కడ మాకు స్థానికంగా ఉన్నటువంటి శివాలయంలో శివపార్వతుల కళ్యాణం, అదేవిధంగా బ్రహ్మోత్సవాలు జరిగాయి. వాటికి సంబంధించిన వీడియోని అప్లోడ్ చేస్తున్నాను. మీరు చూసి ఆనందిస్తారని, స్వామివారి కృపకు పాత్రులవుతారని ఆశిస్తూ आरंभ मुहूर्तः शुभ मुहूर्तो स्थिति भवन्तो महान्तो अनुगृह्णन्तो गुरु ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे सर्वलोकानां प्रसन्नवदनं ध्यायेते सर्वविघ्नोपशान्तये रानाभ्या सामान्याद्यजले प्रणवेन सप्तदाहि पवित्र सपदकराभ्या पामेतराभ्या च ददानमीडक विद्यादेहाय नमः गौं नेत्रेभ्यो नमः गणनान्त्वा गणपतिं हवामहे कविकवीनां ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः भूतिभिश्चेदसोधनम् अस्मिन् हरिद्राबिम्बे सुमुखं श्री महागणपते नमः आवाह्य आवाहनादि मुद्राः प्रदर्श्य पाद्याचमनाभ्यानि दत्त्वा नमः ओम लभोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम फालचंद्राय नमः ओम गजाननाय नमः क्रतुण्डाय नमः शूर्पकर्णाय नमः नमः धूपमाग्रापयामि महागणाधिपतये नमः दीपात्मक्षतानि समर्पयामि अमृतयान्तारणे अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा अमृतं भवतु महागणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् राम संवत्सरे उत्तरायणे हेमन्त ऋतौ कुम्भमासे अशितपक्षे अष्टम्यां शुभदितौ वासरः वासरस्तु इंदुवासर संयुक्ताय विशाखा नक्षत्र संयुक्तायां शुभ नक्षत्र शुभ योग शुभ करण एवं विशेषण विशिष्टाय मश्यां शुभदितस्य देवदेवस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य सृष्टिस्थिति संहारतिरोभावण ग्रह पंचकृत्य परायण भूतस्य आकार उकार मकार नाद बिंदु प्रणवाकार स्वरूपस्य श्री शिवगामि अंबिका सहचर चिदंबरेश्वर स्वामिनः आलये अनुष्ठीयमान 10 दिन उत्सवांगत्वेन पंचम दिवस यागशाला पूजा अनन्तरं उद्वाह कर्मांगं अध्याकरिष्ये तदंगत्वेन स्थलसिद्ध्यर्थं आत्मसिद्ध्यर्थं सर्वोपकरणसिद्ध्यर्थं सिद्ध्यर्थं सिद्धि पुण्याः वाचनं च अध्याकरिष्ये उपस्पृश्य महागणपतये स्वाहा परान्मुखाभ्यं दत्त्वा स्वहृदि संयोज्य शोभनात् क्षेमाय नमः ओम अपापतये नमः ओम तीर्थराजाय नमः ओम जलाधिपतये नमः वरुणाय नमः नानाविध परिमलपत्र पुष्पाजमर्पयामि वरुणाय नमः धूपमाग्रापयामि वरुणाय नमः गजनिमृताम्बूलं समर्पयामि ओम द्रंभगाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय मूलेन दासक्तिर्दत्त्वा समर्प्य अस्मिन् पुण्याः वर्णितपकर्मणि सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम भद्वेन ज्ञातः पुण्यं पुण्याहं वाचयिष्ये ओम वाच्यताम् ओम आपः शिवा तदक्कूर्मशिलाशीनां क्षीरोदशितविग्रहां मौलोपिताङ्कुराकारां मृदामभिप्रदां पासाङ्कुसुधरां शक्तिं क्रियामाधाररूपिणी कुन्देन्दुवर्णां वरदां त्रिनेत्रां
वरदामभयं स्यात् पाशाङ्कुशौ दक्षिणवामहस्ते आधारशक्तिं विरवितन्त्रमौले ॐ ह्रीं आधारशक्तये नमः अनन्ताय नमः ॐ वासिकिने नमः ॐ तक्षकाय नमः ॐ कार्कोटकाय नमः शङ्खपालाय नमः गुलिकाय नमः पद्माय नमः महापद्माय नमः अनन्तासनाय नमः धर्माय नमः नमः धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः राजसाय नमः तामसाय नमः सात्विकाय नमः सिंहासनाय नमः कृतेगाय नमः त्रेतायुगाय नमः द्वापरयुगाय नमः कलियुगाय नमः विविक्ताय नमः नीचाय नमः कालाय नमः मंगलाय नमः केशवाय नमः अदच्चिदाय नमः ऊर्ध्वचेतनाय नमः योगासनाय नमः कंदाय नमः बीजाय नमः अंकुराय नमः नालाय नमः नमः सोममण्डलाय नमः सोममण्डलाधिपते विष्णवे नमः अग्निमण्डलाय नमः अग्निमण्डलाधिपते रुद्राय नमः निमण्डलाय नमः निमण्डलाधिपते ईश्वराय नमः विमलासनाय नमः विमलासनश्चते महाभौ शिवासनाय नमः ओम महाभौम शिवमूर्तये नमः श्यामूर्तं किक्यपाद सर्वांगेषु ओम ओम ईशानमूर्धाय नमः महेन्द्रभक्त्राय नमः ओम अघोरवे नमः वामदेव नमः हम शुद्धोदातमूर्ते नमः ओम ईशानमूर्धाय नमः ओम तत्पुरुषमूर्धाय नमः ओम अघोरमूर्धाय नमः ओम वामदेवमूर्धाय नमः अघोरमूर्धाय नमः ओम वामदेवमूर्धाय शुद्धोदातमूर्ताय नमः ईशानवक्त्राय नमः तत्पुरुषवक्त्राय नमः हे अघोरवक्त्राय नमः हे वामदेववक्त्राय नमः शुद्धोदातवक्त्राय नमः शान्तिकलाय नमः शान्तिकलाय नमः विद्याकलाय नमः प्रतिष्ठाकलाय नमः निवृत्तिकलायै नमः महामहौं शिवाय नमः सर्वाङ्गेषु इति विज्ञस्य दक्षालम्भिनवामनिधृतपदं कृष्णं मृगं चाभयं टङ्कं चाददं वरं च कटगं बिभ्राणकं वामगे वामे लम्भितनिधृतदं यादया देव्यायुधो मध्यतः स्कन्धे नाथ्यगरद्वयेन भजे मध्यदेहाय नमः ओम हौं नेत्रेभ्यो नमः मुखपञ्चक नेत्रे शून्यस्य ओम आत्वावहन्तहरे सचेतस स्वेदैरस्वैः सह केतुमद्भिः वाताजितैर्भलविद्भिर्मनोजिवैरायाः शीघ्रं मम हव्याय सर्वो मूलमन्त्रं मेधादिकलोपेतं प्रचण्डमार्ताण्डोपमं पूरकपूरं ब्रह्मादिकारणत्यागक्रमेण द्वादशान्तमुच्चार्य द्वादशान्तात् पतङ्गपिङ्गाभं ललाटे अवतार्य चंद्रकोटि सदृशं निरस्तुधापिण्डपाण्डुरगं दिक्मण्डलं ध्यात्वा प्राण प्रार्थना विनिर्गत्य अन्तर्गतं विचिन्त्य लक्ष्यमूर्ता आवाहिनद्योदातेन वाक्यस्थापिन्य वामदेवेन पद्मासने संस्थाप्य संहितान्य अघोरेण संहिताप्य निष्ठोर्य तत्पुरुषेण नृत्यपूज्य तज्जनीभ्याम् ईशानेनाविटमूलेन धेनुमुद्रा महामुद्रान्तप्रदर्श्य स्वामिन् सर्वजगन्नाथ यावत् चन्द्रार्कतारकौ तावत्तं प्रीतिभावेन बिभ्येष्मिन् सन्निधिर्भव सुप्रीतो भव सुप्रसन्नो भव वरदो भव स्वामिन्ने प्रसीद प्रसीद इति विज्ञाप्य स्वगदाढ्यं दत्त्वा हृदयादिकरान्तस्थाने हृदयादिमन्त्रान् विन्यस्य मूलेन एकत्वे भाव्यस्त्रेण संरक्ष्य सौजे नागकुण्ट्या मूलेन धेनुमुद्रा महामुद्रां पञ्चमुखी मुद्रां च दत्त्वा नमः सुधा स्वाहान्तेन पाद्याचमनाढ्यानि दत्त्वा स्नानादिकं विभाव्य अद्योदकबिन्दुना संस्नाप्य सूक्ष्मवाससा संवृज्य विचित्र वस्त्राणि कुण्डलाभरणानि मनसा भक्त्या निवेद्य पुष्पाञ्जलित्रेण गच्छ अहंतत्वाय महात्मतत्वाधिपते ब्रह्मणे नमः विद्यातत्वाय विद्यातत्वाधिपते विष्णवे नमः शिवतत्वाय नमः शिवतत्वाधिपते शिवाय नित्य प्रत्याण्डाय पुष्पदानाय गुरलङ्कृत्य मनोरमुद्रां प्रदर्श्य ओम होम ईशानमूर्धाय नमः हेम तत्वक्त्राय नमः ओम अघोरदेव हिम वामदेवके नमः हम शुद्धोदातमूर्ते निवेशितकरां वचाति नमस्तस्ततां श्यामां गणाकशिवकरा वामां संस्थिता ओम ह्रीं मनोन्मन्ये नमः आवाह्य आवाहनादि विधाय अभ्यं दत्त्वा हृदयवामिन्ये नमः सरसे नीलिन्ये नमः शिखाचक्रिण्ये नमः कथापासङ्ख्ये नमः नेत्रेभ्यो गर्जिन्ये नमः अस्त्राय गाम्भिन्यै नमः संपूज्य अर्घ्यं दत्त्वा गन्धपुत्राय नमः एतान् आवाहन स्थापन सन्निधान सन्निरोधन पाद्ये आचमनीये अर्घ्ये पुष्पदानादिभिः अष्टभिः संस्कारे संस्कृत्य पूजयते ब्रह्मणा धेनु पद्म त्रिशूल मकर सृगाख्य अङ्गानां नमस्कारमुद्रान्तं प्रदर्श्य सार्धमेकं भावयेत् द्वितीयावर्णे अघोरदे गंगायै नमः वामदेवमुख्याय गणाम्बिकायै नमः द्योदशमुत्तम्बिकायै नमः हां हृदय शान्तिकलाय नमः शान्तिकलाय नमः विद्याकलाय नमः प्रतिष्ठाकलाय नमः निवृत्तिकलायै नमः इति विन्यस्य वामअमृतकलधरां शेखरे भक्तवस्त्रां पीनोतुङ्गप्रोक्तस्तनभरणमितां यौवनारम्भरूढां नानालङ्कारयुक्तां सरसिजनिलयां बीजसङ्क्रान्तमूर्तिं देवीं भाषाङ्कुशाभ्याम् अभयवरकरां विश्वयोनिं नमामि ओम ह्रीं मनोन्मन्ये नमः महादेव्यै नमः आवाह्य आवाहनादि मुद्राः प्रदर्श्य पाद्याचमनाढ्यानि दत्त्वा आवाहन स्थापन सन्निधान सन्निरोधन तालत्रयदिग्विदिकण्डयोनि नमः सरसे नीलिन्ये नमः शिखाचक्रिण्ये नमः त्वचाय पाशाङ्ख्यै नमः नेत्रेभ्यो खड्गिन्ये नमः अस्त्राय गाम्भिन्यै नमः संपूज्य तद्वामि पीडशक्त्याचनाय नमः पीडशक्तिमूर्तये नमः
ओम ह्रीं पीठशक्ति रक्तवर्णां जलद्वेषीं खड्गकेटकधारिणीं ध्यात्वा पीठेश्वरीं देवीं गतपुष्पादिनार्चयेत् ओम ह्रीं पीठशक्तिये नमः धरतं य अस्मनन्द वामः देवास्मै समान् प्रयच्छन्ते नैकेन पुनश्यवन्ते राज्याय देवसूराजा भवति परिवीताघात् सहस्रयान् भवति जायमानः सन्धीरासः कवयो उन्नयन्ते स्वाधियो मनसा देवयन्तः
मधो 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 क्षीरं तृतीयं वृद्धं चतुर्थकं पंचमं जलं राष्ट्रप्रदस्य छाया संधिमास्पद्योषं पाद्या చిదంబరేశ్వర స్వామి ఆలయం నందు శ్రీ స్వామివారికి కళ్యాణోత్సవం జరుగుతున్నది. ఇప్పుడు కన్నికాదాన సంకల్పం జరుగుతున్నది. కావున భక్తులు అందరూ స్వామివారి పైన ఏకాగ్రచిత్తతో ఉండి మనకి మమ శుభాభ్యాం శుభే శోభనే ముహూర్తే ఆద్య బ్రహ్మణః ద్వితీయ ప్రార్థే శ్వేతవరాహకల్పే वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतकण्ठे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन्ने वर्तमाने व्यवहारिके प्रभवादि षष्टि संवत्सराणां मध्ये स्वस्ति श्री नाम संवत्सरे दक्षिणायने शिशिरऋतुः कुम्भमासे शुक्लपक्षे अष्टम्यां शुभतिथौ संयुक्तायां शुभ नक्षत्र शुभ योग शुभ करण एवं गुण सद्गुण विशेषेण विशिष्टायाम् अस्यां शुभादितौ अस्य देवदेवस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य सौशील सौलभ्य सौमुख्य सौश्र्यादि सकल सौमांगल्य प्राप्ति बल सुमंगलीनां दीर्घ आयुष्य प्राप्त्यर्थं दंपत्योः स्नेहपास अभिवृद्धि बलत्यर्थं सद्भारा पुत्रसन्तान सौभाग्य बलत्यर्थं समस्त कार्याणां लेखरत्व लाभकरत्व कीर्तिकरत्व मनसत्तोषकरत्वार्थं दुःस्वप्न दुर्भीति निवृत्ति द्वारा सुषुप्ति सुसुलग्न प्राप्ति बलार्थं आध्यात्मिक आदिभौतिक तापत्र्य समस्ततो निवारणार्थं मणिमा लहिमा गरिमा प्राप्ति प्राहामि सिद्ध वसिद्ध इत्यादि अर्थसिद्धि प्राप्त्यर्थं विशेषतः भावनात्सव महामंगल कर्मांगत्वेन कन्यादान पूजां च अद्य करिष्ये अक्षतां कृतो निरस्य अपोपस्प्रस्य कनकाभरणैर्युता दास्यां संभेदुभ्यं ब्रह्मलोकचिकेशया विश्वम्भ्यासवभूताः साक्षिण्या सर्वदेवताः इमां कन्यां प्रदास्यामि पितॄणां कारणाय च हिरण्यगर्भगर्भस्थं हेमवीरं विभावशोभो अन्तःपुण्यफलदं जगत्शान्तिं प्रयच्छ मे सर्वभूताः साक्षिण्या सर्वदेवताः इमां कन्यां प्रदास्यामि पितॄणां कारणाय च कन्निकादान मुहूर्तः शुभमुहूर्तो स्थिति भवन्तो महान्तो अनुगृह्णन्तो शुभमुहूर्तोऽस्तु सुप्रतिष्ठितम् अस्तु महापद्माय नमः मांगल्य श्री महालक्ष्मी आश्रयाय नमः मांगल्य श्री महालक्ष्मी मूर्तये नमः हिरण्यवर्णां हरिणीं सुवर्णरतदस्रदां चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो मानवाह्य आवाहनादि मुद्राः प्रदर्श्य पाठ्याचमनाध्यानि दत्त्वा स्नानाद्युपचारान् विदाय वस्त्रगन्धपुष्पाञ्जलिरभ्यर्च्य ओं ह्रां द्रयावमिन्ये नमः ओं ह्रीं सरसे नीलिन्ये नमः ओं ह्रूं शिखाचक्रिन्ये नमः ओं ह्रीं त्वचापासाङ्ख्यै नमः ओं ह्रूं त्वचापासाङ्ख्यै नमः नेत्रेभ्यगड्गिन्ये नमः अस्त्राय गाम्भिन्यै नमः माङ्गल्य महालक्ष्मी नमः सकलाराधनेश्वर्चितं धूपदीप नैवेद्यादिना सन्तोष्य दीपान् समग्रान् समर्पयामि कदे व्रताम्बूलं समर्पयामि देवी च विष्णवे विष्णुपत्नी च देवी तन्नो लक्ष्मी
मालिनीं सुवर्णरजतस्रजाम्यसः कर्दमेन प्रदा भूता मैशम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु निज्ञाने चिक्लीतवस मे गृहे निजदेवीं मातरज्ञश्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वाहात् विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीरञ्जस्समायुष्यमारोग्यमाविधा శోభామానం మహీయతే. అమ్మవార్లకు మాంగళ్య ధారణం జరగనున్నది. భక్తులు ఎవరైనా బయట ఉంటే మండపం వద్ద రావాల్సిందిగా కోరుచున్నాము. తిరుమాంగళ్య ధారణం జరగనున్నది. ఆలయ కమిటీ సభ్యులు అందరూ ఆలయం వద్ద రావాల్సిందిగా కోరుతున్నాము. महादेवी महादेवी ध्याये सततम् सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी ईशान सर्वेशानां ईश्वर सर्वभूतानां ब्रह्मादिब्रह्मणे
विष्णुस्त्वान् वेद पंचवसुभ्य विष्णुस्त्वान् वेद षड्भोदा विष्णुस्त्वान् वेद सप्तसप्तेभ्य विष्णुस्त्वान् वेद होत्रेभ्यो विष्णुस्त्वान् वेद అర్చక స్వాములు మీ వద్ద ఇప్పుడు తట్టదస్తారు. మీరు తమకు తోచిన కానుకలు ఏదైనా ఉంటే చేతిలో స్వామి అమ్మవార్లకు పాద కానుక అని చెప్పి స్వామి అమ్మవార్లకు మనము వివాహం పోతే ఎవరైనా గిఫ్ట్ ఇస్తాము. కాకపోతే ఇక్కడ స్వామి అమ్మవార్లకు మనం వచ్చి గిఫ్ట్ ఇచ్చే స్థాయిలో లేదు కాబట్టి పాద కానుక వాళ్ళకు పాదానికి మనం సమర్పణం చేయడం కోసము అర్చక స్వాములు తట్టలేస్తారు. మీరు అందులో పాద కానుక ఏదైనా సమర్పించవలసిందిగా కోరుచున్నాము. यं नार्युपभ्रोते अग्नौ लाजानावदे दीर्घायस्त्वमे पदेर्धीवात् सरधश्यतो इति द्विवारं हुत्वा आतिष्ठेमुपदिष्ठ आज्याहुतिप्रदक्षिणं तुभ्यमग्रे पर्यवहन् सूर्यवहन्तु सह पलापतिभ्यो जेधा अग्ने प्रदया सह आतिष्ठेम पुनः पत्नीमग्निजा सहवत्ससा दीर्घायुराः शरदः सतो आतिष्ठेम आतिष्ठेमति सर्वः सतो गादे गादे अघोरास्त्रं फट् स्वाहा ओम चुरिकास्त्रं फट् स्वाहा ओम ह्रीं कृष्णवासिसे सिंहवदने महावदने महाभैरवी सर्वशत्रुकर्म विध्वंसिनी परमंत्रज्ञेने सर्वभूतकर्म सर्वभूतान् बन्धबन्ध विज्ञान चिन्ति चिन्ति सर्वव्याधि निग्रहनिष्ठा भक्तिवचनज्वालादिव्यकरणोत्रे कालदष्टप्तिङ्ग्रे ह्रीं स्वाहा ओम हां हौं शिवास्त्राय फट् स्वाहा नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय श्रीमन्महादेवाय पूर्णाहुत्तमां जहादे सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतोऽयं वै पूर्णाहुतिः अस्यामेव तिष्ठति ॐ शिवाय
वयं वै श्रवणाय कुर्मः समे कामां कामकामाय वक्ष्यमः कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम मध्यपूर्वं संकल्पित प्रकारेण जमानस्य सर्वेषां भक्त महाजनानां क्षेम आरोग्यार्थमष्टकाम्यार्थं शिवगाम्यम्बिका समेत शिव चिदंबरेश्वर स्वामिनः दिव्य पादारविंदयोष्टार्चनं च करिष्ये। ओम भवाय देवाय नमः ओम सर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम वसुपतेर्देवाय नमः ओम रुद्राय देवाय नमः ओम उग्राय देवाय नमः ओम भीमाय देवाय नमः ओम मगधोर्देवाय नमः ओम भवस्य देवस्य पत्न्यै नमः ओम सर्वस्य देवस्य पत्न्यै नमः ओम ईशानस्य देवस्य पत्न्यै नमः ओम वसुपतेर्देवस्य पत्न्यै नमः ओम रुद्रस्य देवस्य पत्न्यै नमः ओम उग्रस्य देवस्य पत्न्यै नमः ओम भीमस्य देवस्य पत्न्यै नमः ओम मगधोर्देवस्य पत्न्यै नमः। ओम भवं देवं दर्पयामि सर्वं देवं दर्पयामि ईशानं देवं दर्पयामि वसुपतिं देवं दर्पयामि रुद्रं देवं दर्पयामि उग्रं देवं दर्पयामि भीमं देवं दर्पयामि महान्तो देवं दर्पयामि भवस्य देवस्य पत्न्यै दर्पयामि सर्वस्य देवस्य पत्न्यै दर्पयामि ईशानस्य देवस्य पत्न्यै दर्पयामि वसुपतेर्देवस्य देवस्य पत्न्यै दर्पयामि रुद्रस्य देवस्य पत्न्यै दर्पयामि उग्रस्य देवस्य पत्न्यै दर्पयामि भीमस्य देवस्य पत्न्यै दर्पयामि। दर्पयित्वा ऊकी भवति चंद्रमा बाबां पुष्पवान् प्रजावान् वसुमान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतन वायुर्वा अपामायतन असो वै दपन्नवामायतन चंद्रमा वा अपामायतन नक्षत्राणि वा अपामायतन पर्जन्यो वा अपामायतन संवत्सरो वा अपामायतन यत् संवत्सरस्यायतनं वेद आपो वै संवत्सरस्यायतन एवं वेद योक्तनाम प्रतिष्ठितां वेद प्रतिष्ठति गौरीमिमाय सलिलानि दक्ष्यन्ते कवदे दिवदे चातुष्पदे अष्टावदे नवदे बभूवदे सहस्राक्षरा परमेभ्यो मन्ये नमो हिरण्यभागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदये उमापदये वसुपतये नमो नमः। शिवगाम्यम्बिकासमेत शिवसुन्दरेश्वर स्वामिने नमः। वेदोक्त मंत्र पुष्पांजलि समर्पयामि। देवदेवत्वमय देवदास सर्वमे अखिलांड कोटि ब्रह्मांड नायके चतुर्वेद प्रिय चतुर्वेदम अवतारय ओम अग्निमेले पुरोहितम यज्ञस्य देव मृत्युजो होदाहारं रत्नदादाव हरि न्यायेन मार्गेण महिमहेशा गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी शक्तिशालिनी देशो युं शोभतः ब्राह्मणाः सन्ति निर्भयाः भगत्यो नमः। स्वस्ति मन्त्रार्था सत्यास्तबला सन्ति भवन्तो महान्तो अनुगृह्णन्तु। अस्य देवदेवस्य महादेवस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य वेदान्तवेद्यस्य वेदसार सिद्धान्त आगमस्य वेदविनुदस्य मूर्ति अष्टकस्य भवादिमूर्तीश्वरात्मकस्य निधिन नयनस्य उदिन समनस्य जटिल शीर्षस्य प्रणवार्थसारस्य प्रणवार्तिसनस्य सर्वज्ञत्व सर्वेश रक्तत्व संधानस्य पूर्णगण विभूषितस्य नंदी प्रिंकी संड गुंडोदस्य स्व इच्छा परिकृत लोक अनुग्रहस्य पंचविंशति लीला विग्रहस्य अखिल वरेण्यस्य अखिल सरेण्यस्य अखिल मंगलाकारस्य अखिल मंगलाकारस्य अखिल भक्त हृदयाकारस्य श्री शिवगामी अम्बा सर्व सिदंबरेश्वर आलयस्य प्रतिवर्ष अनुष्ठीयमान ध्वजारोहण महोत्सव करुणांगत्वेन पंचमदिवस सायंतने उद्वाग कर्मांगत्वेन दिव्य गंधानिलेपन हेमभट्ट मकुट कुंडल हार केयूर रूप रत्नावर्ण सर्व मार्गालंकार्चित नृत्य गीत वाद्य प्रदक्षिण जप नैवेद्यान्तं पूजादिभिर्भवन्तः महान्तः अनुगृह्णन्तु। सर्वेषां व्यापार प्रकृतिनाम् अगरग न्याय मार्गेण व्यापार विवर्त्यर्थम् व्यापार तत्पूर्वकं व्यापार स्थाने सगयं धर्मः उत्तरोत्तम श्री शिवगामी अम्बा सर्व सिदंबरेश्वर स्वामी पादात्मिकं भवतु। శ్రీ శివగామి అంబికా సమేత చిదంబరేశ్వర స్వామి ఆలయం నందు 13వ సంవత్సర బ్రహ్మోత్సవం భాగంగా ఈరోజు 5వ రోజు సాయంకాలం కళ్యాణోత్సవం జరిగేది. ఇప్పుడు మహాపూర్ణాహుతి జరుగునున్నది, దీపారాధన జరుగునున్నది. ఈ దీపారాధన అయిన తర్వాత జనాలు ఒక లైన్గా వచ్చి విభూతి ప్రసాదం తీసుకొని
శ్రీ